ॐ श्री महागौरी स्तोत्रम् देवी महागौर्यै नमः। या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां
ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुर्किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वमहे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुर्किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्
त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो ग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुर्किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभो ग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुर्किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी
महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो या देवी सर्वभूतेषु मां महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं भजेऽहं पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयुरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्ताकपोलां
कमनीयां लावण्यां मृडालां चन्दनगन्धलेप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हे तापत्रयविनाशिनीं वरदा चैतन्यमयीं महागौरीं प्रणमाम्यहम् ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनौ